आयुष्य जप मंत्र ओम आयुख्यम वर्चस यज्ञ राय स्पोखम उद्भेदम एदग्गुं हिरण्यं वर्चस्व जैत्राय विशतादुमा ओम न तद्रक्षाग्गुं सेनापिशाचास्तरन्ति देवानामोजः प्रथमयज्ञं येतत यो विभर्तिदाक्षायणग्गुं हिरण्यग्गुं स देवेखु कृणुते दीर्घमायुः स मानुख्येखु कृणुते दीर्घमायुः ओम जदावधनंदाक्षायण हिरण्यगुं शतानीकाय सुमनस्यमानाः तन्म आवधनामि शतशारदाय युक्मांजरदष्ट्यर्जधासं पितृविसर्जन मंत्रः ओम बाजे बाजे वत बाजिनो धने घो विप्रा अमृतारितज्ञाः अस्य मद्धाः पिवतमादयद्वन् तृप्ता जात पथिभिर्देवजानैः पितृनुब्रजन मंत्रः ओम आमाबाजस्य प्रसुवो जगम्य देमेद्यावा पृथिवी विश्वरूपे आमागन्तं पितरा मातरा चामा सोमो अमृतत्वेन गम्यात् आचार्यवर्ण मंत्रः ओम बृहद्वदे अदियादर्जो अर्हाद्विमद्विभादि क्रतुमज्जनेहो जद्दीदयच्छव हरित प्रजा तदस्माशु द्रविणन्देहि चिद्रम् उपयामग्रहीतोऽसि बृहद्वदये त्वेघते जो निर्बृहद्वदये त्वा ब्रह्मवर्ण मंत्रः ओम ब्रह्मज्ञानं प्रथमं पुरस्ताद्भिसीमतः सुरुचोब्बेन आवह सबुद्ध्या उपमा अस्य विष्ठाः सदश्च योनिम सदश्च विवः सदस्य वर्ण मंत्रः ओम सदसद्वति मद्भुतं प्रियमिन्द्रस्य काम्यं सनिमेधामयाशिखग्गुं स्वाहा ऋत्विक वर्ण मंत्रः ओम एतावद्रूपं यज्ञस्य यद्देवैर्ब्रह्मणा कृतं तदेतत्सर्वमाप्नोति यज्ञे सौत्रामणि सुते पत्नी कंकण बंधन मंत्रः ओम तं पत्नी भीरनुगच्छेम देवाः पुत्रैर्भ्रातृभिरुतवा हिरण्यैः नाकं गृभ्णानाः सुकृतस्य लोके तृतीये पृष्ठे अधिरोचने दिवः मंत्र पुष्पांजलि मंत्राः हरिः ओम गणानान्त्वा गणपति गुं हवामहे प्रियाणान्त्वा प्रियापति गुं हवामहे
निधिनान्द्वा निधिवदिग्वङ्गः वा महेभ्यसो मम अहमजानि गर्भधमध्वमजा श्रीगर्भधम् श्रीश्च ते लक्ष्मीश्च पत्न्या बहोराद्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् कृष्णन्निघाणामुम् इघाण सर्वलोकम् इघाण अम्बे अम्बिगे मालिगे नमानयति कश्चन सदस्यश्वगः सुभद्रिगाङ्गाम्बीलवासिनीम् तन्त एतमनुजोऽहं भराम्येने गत्वदपचे तयाता अग्नेः प्रियं पाथोपीतम् सग्गुं श्रवभागास्थेः बृहन्तः प्रतरिष्ठाः परिधेयाश्वदेवाः मूर्धानन्दिवो अरदिं पृथिव्या वैश्वानरमृत आजातमग्निम् कविगुं सम्राजमतिथिञ्जनान मासन्नापद्रञ्जनयन्त देवाः प्रोह्यमाणः सोम आगतो वरुण आसन्ध्यामासन्नोऽग्निराग्निद्रु इन्द्रो हविर्धाने सर्वोपावर्ह्यमाणो विश्वे देवाः विश्वे देवा अग्गुंशुखुन्युक्तो विष्णुराप्रीतपा आप्याज्यमानो यमः सूयमानो विष्णुः संभ्रियमाणो वायुः पूयमानः शुक्रः पूतः शुक्रः क्षीरश्रीर्मन्धि सक्तुश्रीर्विश्वे देवाः इते वैधिसूनव आशुषेवाश्वाभिषान्दन्वा संविषश्वाश्विनाध्वर्जु साधयतामिहत्वा पृथिव्याः पुरी घमस्यसो नामतान्त्वा विश्वे अभिगृणन्तु देवाः कोडशीस्तोम ओजो द्रविणं चतुश्चत्वारिगुं षस्तोम भरचो द्रविणं अग्नेः पुरीघमस्यप्सो नामतन्त्वा विश्वे अभिगृणन्तु देवाः समिद्धे अग्नावधिमा महान उक्थपत्र ईड्यो गृहीतः तप्तं घर्म परिगृह्यायजन्तोर्जा जदज्यमयजन्त देवाः यस्येमाः प्रदिशो यस्य बाहु कस्मै देवाय हविघाभिधेम ज आत्मदा बलदा यस्य विश्व उपासते प्रशिखं यस्य देवाः अना
स्त्वन्नो अदिदिः कृणोतु क्षत्रन्नो अश्वो भरताग्गुं हविक्मान्ना इमानुगं भुवनाशीघधामेन्द्र स्तब्विश्वे देवाः बृहस्पते सवितुर्बोधयैनग्गुं सग्गुं शीतञ्चित् सन्तताग्गुं सग्गुं शीशादे बद्धयैनं महते सौभगाय विश्व एन मनुमदन्तु देवाः प्रजापतेस्तपसा बाबृधानः सद्यो जातो दधिषे यज्ञमग्ने स्वाहा कृतेन हविषा पुरोगाया हि साध्या हविरदन्तु देवाः सद्यो जातोऽभ्यमिमीत यज्ञमग्निर्देवानामभवत्पुरोगाः अस्य होतुः प्रतिश्रितस्य वाचि स्वाहा कृतज्ञं हविरदन्तु देवाः अस्मे रुद्रामेहना पर्वतासो वृत्रहत्ये भरहूतौ सयोघाः जाहाशग्गुं सते स्तुवते धायि पुज्र इन्द्रज्येष्ठा अस्मान् अवन्तु देवाः न हि स्पशमविन्दन्नन्यमस्माद्वैश्वानरात्पुर एतारमग्नेः एमे नमवृधन्नमृता अमर्द्यं वैश्वानरं क्षैत्रजित्याय देवाः यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेहनागं महिमानः सचन्द यद्र पूर्वे साध्याः सन्ति देवाः ॐ राजाधिराजाय प्रसह्यसाहिने नमो वयं वै श्रवणाय गुर्महे समेकामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः ॐ स्वस्ति साम्राज्यं भोज्यं स्वाराज्यं वैराज्यं पारमेष्ठ्यं राज्यं महाराज्यमाधिपत्यमयम् समन्तपर्यायै स्यात् सार्वभौमः सार्वायुः आन्तादापरार्धात् पृथिव्यै समुद्रपर्यन्ताया एकराडिति तदप्येकः श्लोको भिगीतो मरुतः परिवेष्टारो मरुत्तस्यावसन् गृहे आवीक्षितस्य कामप्रेर्विश्वे देवाः सभासद इति ॐ विश्वतश्चक्षुरुतभिश्वतो मुखोभिश्वतो बाहुरुतभिश्वतस्पात् स
सम्बाहुभ्यान्धमदि सम्पदद्रैर् द्यावा भूमि जनयन्देव एकः। अथ रुद्रयागे वसोर्धारा मन्त्राः। ॐ समास्त्वाग्नरीतवो वर्धयन्तु संवत्सरारिघयो यानि सद्या सन्दिव्येन दीदिः रोचनेन विश्वा आभाहि प्रदिशश्चतश्रः। सञ्चेद्यस्वाग्ने प्रचबोधयैनमुच्चतिष्ठ महते सौभगाय। माचरिघदुपसत्ताते अग्ने ब्रह्माणस्ते यशसः सन्तु मान्ये। त्वामग्ने वृणुते ब्राह्मणा इमे शिवो अग्ने संपरणे भवानः। सपत्नः नो अभिमादिजिच्छस्वे गये जागृह प्रयुच्छन्न। इहैवाग्ने अधिधारयारयिं मात्वा निकरन् पूर्वजितो निकारिणः। क्षद्रमग्ने सूयमस्तु तुभ्यमुपसत्ता वर्धतान्ते अनिष्ठेतः। क्षणेनाग्ने स्वायुः सग्गुं रभस्वमित्रेणाग्ने मित्रधेये जातस्व। स जातानां मध्यमस्था एधि राज्ञामग्ने विहव्यो दीदिह। अतिनिहो अतिस्त्रिधोत्यचित्तिमत्यरातिमग्ने विश्वाह्यग्ने दुरिता सहस्वाथास्मभ्यग्गुं सह वीराग्गुं रयिन्दाः। अनादृख्यो जातवेदा अनिष्ट्रेतो विराडग्ने क्षत्रभृद्दीदिहीह। विश्वा आशाः प्रमुञ्चन्मानुघिर्भियः। शिवेभिरद्य परिपाहि नो बृधे। बृहस्पते सवितर्बोधयैनग्गुं सग्गुं शीतञ्चित्सन्तराग्गुं सग्गुं शिशाधि। वर्धयैनं महते सौभगाय विश्व एनमनुमदन्तु देवाः। अमुद्रभूयादधजद्यमस्य बृहस्पते अभिषद्दे रामुञ्चः। प्रत्यौहतामश्विना मृत्युमस्माद्देवाना मग्नेभिघजा शचीभिः। विष्णोर्नोकं बीर्जाणि प्रवोचञ्जः। पार्थिवानि भीममेरजाग्गुंसि। यो अस्कभायदुत्तरग्गुं सदस्दं विचक्रमाणस्त्रेधोरुगायो विष्णवे त्वा। दिवो वा विष्ण उत वा पृथिव्या महो वा विष्ण उरोरन्तरिक्षात्। उभा हि हस्ता वसुना प्रेणस्वा प्रयच्छ।
दक्षिणादोतसभ्याभिषणवेत्वा प्रातद्विष्णुस्तवते वीर्जेण मृगो न भीमः कुचरो गिरिष्ठाः यस्योरुघुत्रिघु विक्रमणे क्वधिक्षियन्ति भुवनानि विश्वा विष्णोराराटमधि विष्णोः स्नप्त्रेस्थो विष्णोः स्यूरसि विष्णोर्ध्रुवोऽसि वैष्णवमधि विष्णवे त्वा इदं विष्णुर्विचक्रमे त्रेधानि दधे पदम् समूढमस्य पग्गुं सुरे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः अतो धर्माणि धारयन् आप्यायस्व समेतु ते विश्वतः सोमवृष्ण्यम् भवाब्बाजस्य सङ्गते सन्ते पयाग्गुंसि समजन्तु बाजाः संवृष्ण्यान्यभिमातिखाः आप्यायमानो अमृताय सोमदिविश्रवाग्गुं सुत्तमानिधिह्वा आप्यायस्वमदिन्तमसोमविश्वे भिरग्गुं शुभिः भवानः सप्रथस्तमः सखाब्रिधे आशीर्वादमन्त्राः ॐ ब्रीधिव्या अहमुदन्तरिक्षमारुह मन्तरिक्षाद्दिवमारुहम् दिवो नाकस्य पृष्ठात् स्वर्ज्योतिरगा महम् स्वर्यन्तो नापेक्षन्त आद्याग्गुं रोहन्ति रोहति यज्ञं ये विश्वतो धारग्गुं सुविद्वाग्गुं सोविते निरे अग्ने प्रेहि प्रथमो देवयताञ्चक्षुर्देवाना मूतमर्त्यानां मा यक्षमाणा भृगुभिः सजोहाः स्वर्जन्तु यजमानाः स्वस्ति बोधा मे अस्य वचसो जविष्ठमग्गुं हिष्टस्य प्रभृतस्य स्वधावः पीयचित्वो अनुत्वो गृणातिबन्धारुष्टे तन्वं वन्दे अग्ने स बोधिसूरिर्मघवाब्बसुपते वसुदावन्ना युयोध्यस्मद्वेखाग्गुंसि विश्वकर्मणे स्वाहा पुनस्त्वादित्या रुद्राब्बसवः समिन्धतां पुनर्ब्रह्माणो वसुनीधजज्ञैः घृतेन त्वं तन्वं वर्धयस्व सत्याः सन्तु जजमानस्य कामाः ॐ सहस्रशिरेखा पुरुषः सहस्राक्षः सहस्रपातो
सभूमिगुं सर्वादस्मृद्वात्यतिष्ठद्दशाङ्गुलम् पुरुह एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उदामृतद्वर्येषानो जदन्येनातिरोहति एतावानस्य महिमादो ज्यायांश्च पुरुहः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदैत्पुरुहः पादोऽस्येहाभवत्पुनः ततो विख्वं व्यक्रामत्साशन नशने अभि ततो विराडजायत विराजो अधिपुरुहः स जातो अत्यरिच्यात पश्चाद्भूमिमथो पुरः तस्माद्यज्यात् सर्वहूतः संभृतं बृहदाज्यं पशूंस्तांश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्माद्यज्याद्जर्बहूतरीचः सामानि जज्जिरे छन्दागुंसि जज्जिरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजाजन्त जे केचो भजादतः गावो हजज्जिरे तस्मात्तस्माज्जाता अजावयः तं जज्यं वरिषिप्रोक्षन् पुरुहं जातमग्रतः तेन देवा अजयन्त साध्या ऋघजश्च जे जत्पुरुहं व्यदधुः कतिधाव्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमसीद्बाहुराजन्यः कृतः ऊरुदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखा दग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीर्ष्णोद्यौहौ समवर्धत पद्भ्यां भूमिर्दिशः श्रोत्रात्तथा लोकां अकल्पयन् यत्पुरुखेण हविः देवाजज्यमतन्वत बसन्तोऽस्यासीदाज्यं ग्रीक्म इद्मः शरद्धवीः सप्तास्यासन् परिधयस्त्रीः सप्तसमिधः कृताः
देवाज्यजयन्तन्वाना अवधनन् पुरुघं पशुम् यज्येन यज्यमायजं तदेवास्तानि धर्माणि प्रथमन्यासन्न तेहनागं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताग्रे तस्या त्वष्टाब्बिदाधद्रूपमे तेतन्वर्ध्यस्य देवद्वमाजानमग्रे वेदाहमेतं पुरुघं महान्तमादिद्यावर्णन्तमसः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तरजायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन्नः तद्दुर्भुवनानि विश्वा जो देवेभ्य आदपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् जस्त्वैवं ब्राह्मणो विद्या तस्य देवा अशन्वशे श्रीश्च ते लक्ष्मीश्च पत्न्या बहोराद्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तं मा कृष्णन्निखाण मुम्म इखाण सर्वलोकम्म इखाण ॐ वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसीतिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे श्वश्च मे यज्येन कल्पन्तं प्राणश्च मे पानश्च मे व्यानश्च मे शुश्च मे चित्तं च म आधीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे यज्येन कल्पन्तं मा ओजश्च मे सहश्च म आत्मा च मे तनुश्च मे शर्म च मे बर्म च मेऽङ्गानि च मे स्थीनि च मे परुगुङ्खि च मे शरीराणि च म आयुश्च मे जरा च मे यज्येन कल्पन्तं जैष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे
महिमा च मे बरिमा च मे प्रथिमा च मे बरिहिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे यज्ञेन कल्पन्तां मा सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महज्ज मे क्रीडा च मे मोदश्च मे जातं च जनिह्यमाणं च मे सूक्तं च मे सुकृतं च मे यज्ञेन कल्पन्तां मा ऋतं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे न मिद्रं च मे भयं च मे सुखं च मे शयनं च मे सुखाश्च मे सुदीनं च मे यज्ञेन कल्पन्तां मा जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञातरं च मे सूश्च मे प्रसूश्च मे शीरं च मे लयश्च मे यज्ञेन कल्पन्तां मा षं च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वशीयश्च मे यशश्च मे यज्ञेन कल्पन्तां मा ऊर्च मे सूनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सग्धिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च औद्भिद्यं च मे यज्ञेन कल्पन्तां मा च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुवयं च मे क्षितं च मे नं च मे क्षुच्च मे यज्ञेन कल्पन्तां मा वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपत्यं च मरिद्धं च मरिद्धिश्च मे क्लृप्तं च मे क्लृप्तिश्च मे मतिश्च मे सुमतिश्च मे यज्ञेन कल्पन्तां मा ब्रीहयश्च मे जवाश्च मे माघाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे णवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे यज्ञेन कल्पन्तां मा अश्मा च मे मृत्तिका च मे गिरयश्च
मे पर्वताश्च मे शिखताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे श्यामञ्च मे लोहञ्च मे सीसञ्च मे त्रपुच मे यज्ञेन कल्पन्ताम् अग्निश्च म आपश्च मे विरुधश्च म ओखधयश्च मे कृष्टापच्याश्च मे कृष्टापच्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च च मे यज्ञेन कल्पन्ताम् वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मेऽर्थश्च म एमश्च म इत्याच मे गतिश्च मे यज्ञेन कल्पन्ताम् अग्निश्च च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूखा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे यज्ञेन कल्पन्ताम् मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मरुदश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे यज्ञेन कल्पन्ताम् पृथिवी च म इन्द्रश्च मेऽन्तरिक्षञ्च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे यज्ञेन कल्पन्ताम् अग्गुंशुश्च मे रश्मिश्च मे दाभ्यश्च मे धिपतिश्च म उपाग्गुंशुश्च मेन्द्रजामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च जम आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे यज्ञेन कल्पन्ताम् आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निष्कैवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पात्नीवतश्च मे हारियोजनश्च मे यज्ञेन कल्पन्ताम् श्रुचश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे धिखवणे च मे पूतभृच्च म आधवनीयश्च मे भेदिश्च मे बर्हिश्च मे बभृतश्च मे स्वगाकारश्च मे
यज्ञेनाकल्पन्ताम्मा अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मेऽङ्गुलयः शक्करयो दिशश्च मे यज्ञेन कल्पन्ताम्मा व्रतं च मऋतवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे उर्वष्ठीवे बृहदुरधन्तरे च मे यज्ञेन कल्पन्ताम्मा एका च मे तिश्रश्च मे तिश्रश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च म एकादश च म एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च म एकविंशतिश्च म एकविंशतिश्च मे त्रयोविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च च मे यज्ञेन कल्पन्ताम्मा चतस्रश्च मेष्टौ च मेष्टौ च मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विंशतिश्च मे विंशतिश्च मे चतुर्विंशतिश्च मे चतुर्विंशतिश्च मेऽष्टाविंशतिश्च मेऽष्टाविंशतिश्च मे द्वात्रिंशच्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मेऽष्टाचत्वारिंशच्च मे यज्ञेन कल्पन्ताम्मा इति श्रीशुक्लयजुर्वेदमन्त्रसंहिता समाप्ता। हरिः ॐ तत्सत् श्रीगुरुभ्यो नमः। हरिः ॐ।